एकाक्षः पुनात् पुनरेकाक्षः पुनातो गायत्री मंत्रनी आहुति जमणा हाथे आ रीते मृग मुद्रा करी अने स्वाहा कहीने आहुति आपवानी छे। मंत्र जाते बधाए आहुति आपनारे मोटा अवाजे बोलवानो छे। ओम भूर्भुवः स्वाहा तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्रीदं नमः। ओम भूर्भुवः स्वाहा भूर्भुवः स्वस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्रीदं नमः। ओम भूर्भुवः स्वाहा स्वाहा। इदं गायत्रीदं नमः। ओम भूर्भुवः स्वाहा स्वाहा। इदं गायत्रीदं नमः। ओम भूर्भुवः स्वाहा तत्सवितुर्वरेण्यं स्वाहा। इदं गायत्रीदं नमः। ओम भूर्भुवः स्वाहा धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्रीदं नमः। ओम भूर्भुवः स्वाहा तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्रीदं नमः। ओम भूर्भुवः स्वाहा तत्सवितुर्वरेण्यं बोलो बता स्वाहा। इदं गायत्रीदं नमः। ओम भूर्भुवः स्वाहा स्वाहा। इदं गायत्रीदं नमः। ओम भूर्भुवः स्वाहा स्वाहा। इदं गायत्रीदं नमः। ओम भूर्भुवः स्वाहा तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्रीदं नमः। ओम त्र्यम्बकं यजामहे ओम पुनात् पुनरेकाक्ष पुनात् पुनरेकाक्ष पुनात् ओम भूर्भुवः स्वाहा तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्रीदं नमः। ओम भूर्भुवः स्वाहा तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्रीदं नमः। ओम भूर्भुवः स्वाहा तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्रीदं नमः। ओम भूर्भुवः स्वाहा तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्रीदं नमः। धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्रीदं नमः। मृत्युंजय मंत्र आहुति लगता है
रसद न तुम जीवन में, जब तक मिलो न तुम जीवन में, शांति कहाँ मिल सकती मन में, खोज फिरा संसार सदगुरु एक तुम्ही आधार, सदगुरु कैसा भी हो तैरनहारा, मिले न जब तक शरण सहारा, हो न सका उस पार, सदगुरु एक तुम्ही आधार, सदगुरु हे प्रभु तुम है विविध रूपों में, हमें बचाते भव कूपों से, आधार सदगुरु, बोलिए सदगुरु देव की जय। નમસ્કાર. આપણે બિલકુલ ઓછી માત્રામાં હવન સામગ્રી લેવાની અને સ્વાહા વેદાની સાથે સ્વાહા કરવાની. ઓમ ભૂર્ભુવઃ સ્વઃ તત્સવિતુર્વરેણ્યં ભર્ગો દેવસ્ય ધીમહિ ધિયો યો નઃ પ્રચોદયાत् સ્વાહા. ઇદં ગાયત્રી ઇદં નમઃ. ઓમ ભૂર્ભુવઃ સ્વઃ તત્સવિતુર્વરેણ્યં ભર્ગો દેવસ્ય ધીમહિ ધિયો યો નઃ પ્રચોદયાत् સ્વાહા. ઇદં ગાયત્રી ઇદં નમઃ. ઓમ ભૂર્ભુવઃ સ્વઃ તત્સવિતુર્વરેણ્યં ભર્ગો દેવસ્ય ધીમહિ ધિયો યો નઃ પ્રચોદયાत् સ્વાહા. ઇદં ગામલાનો મંત્ર છે. સ્વાહા આવે ત્યારે સા કરવાનું, ત્યાંથી લઈને તૈયાર રહેવાનું. ઓમ ષણ્ણો મિત્ર સંવર્ણ ષણ્ણો ભવત્વર્યમા षण्ण इंद्र बृहस्पतिः षण्णो विष्णुरुक्रम नमस्ते वायो त्वमे प्रत्यक्षं ब्रह्मासि त्वमे प्रत्यक्षं ब्रह्म वदिष्यामि सत्यं वदिष्यामि ऋतं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु वक्तारम् अवतु वक्तारम्. ओम शान्तिः शान्तिः शान्ति. ओम भूर्भुवः स्वः स्वाहा. શાંતિના ત્રણ મંત્ર પછી પૂર્વ સ્વ અને પછી સ્વાદ હશે. બીજો મંત્ર ઓમ યશ્છંદસા વૃષભો વિશ્વરૂપ સંદેભ્યો દેવતાत् સંબભૂવ સમેન્દ્રો મેધયા શૃણોતુ અમૃતસ્ય દેવધારણો ભૂયાસં શરીરં મે વિચર્ષણં जिह्वा मे मधुमत्तमा कर्णाभ्यां भूर्मिश्रं ब्रह्मण कोशोषि मेधया पीहित श्रुतं मे गोपाय. ओम शांतिः शांतिः शांति. ओम भूर्भुवः स्वः स्वाहा. ત્રીજો મંત્ર ओम यश्छंदसा वृषभो विश्वरूप संदेभ्यो देवतात् संबभूव समेन्द्रो मेधया शृणोतु अमृतस्य देवधारणो भूयासं शरीरं मे विचर्षणं जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरिमिश्रं ब्रह्मण कोशोषि मेधया पीतः. ओम श्रुतं मे गोपाय. ओम शांतिः शान्तिः शान्ति. ओम भूर्भुवः स्वः स्वाहा. ओम सहनावतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै. ओम शान्तिः शान्तिः शान्ति. ओम भूर्भुवः स्वः स्वाहा. ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते. ओम शान्तिः शान्तिः शान्ति. ओम भूर्भुवः स्वः स्वाहा. ओम आप्यायन्तु मम्मागानि वा प्राणश्चक्षुश्रोत्रमथो पल्लवेन्द्रियाणि च सर्वाणि सर्वं ब्रह्मोपनिषदम्.